अर्दयित्वा पुरीं लङ्कां विवाद्य च मैथिलीं सम्रार्दो गमिष्यामि मिषदां सर्वरक्षसाम् एवमुक्त्वा महाबाहु चैत्यस्थो हरियोतपः ननाद भीमनिर्हारादो रक्षसां जनयन् भयम् तेन शब्देन महता चैत्यबाला शतं ययुः गृहीत्वा विविधानस्त्रान् प्रासान् घट्कान् परस्वदान् विसृजन्तो महाकाया मारुतिं पर्यवारयन् देकदाभिर्विचित्राभिर्परिगैकाञ्चनाङ्गदैः अजज्ञुर्वानरश्रेष्ठां बाणैश्चादित्यसन्निभैः आवर्त इव काङ्गाह्य तोयस्य विपुलो महान् परिशिभ्य हरिश्रेष्ठां सबभौ राक्षसां गणः ततो वातात्मजग्रतो भीमरूपं समास्थितः प्रासादस्य महान्तस्य स्तम्भं हेम परिष्कृतम् उत्पाटयित्वा वेगेन हनुमान् भवनात्मजः ततस्तं प्रामयामास सगदारं महाबलः तत्र चाग्निसमभवत् प्रासादश्चाप्यदह्यत दह्यमानं तदा दृष्ट्वा प्रासादं हरियोधभ स राक्षससदं हत्वा वज्रनेन्द्र इवाशुरन् अन्तरिक्षेश स्थितः सीमानिदं वचनमब्रवीत् मातृशानां सहस्राणि विसृष्टानि महात्मनां बलिनां वानरेन्द्राणां सुग्रीववशवर्तिनाम्।